अथ पञ्चविंशोऽध्यायः। मिथुनराशेः आर्द्रानक्षत्रस्य द्वितीयचरणम्। शिव उवाच शृणु देवी वरारोहे नृणां वै पूर्वजन्मनि यत्कृतेन महाघोरे नरके परिपच्यते। उज्जयिन्यां पश्चिमे द्वारे वैश्यो वसति भाग्यवान् धनधान्यसमायुक्तः स्वधर्मनिरतः सदा। एवम् अर्धवयो जातं दरिद्रत्वं ततोऽभवत् व्यापारार्थं ततो देवी विप्रस्वर्णं गृहीतवान्। फलविंशं प्रमाणेन व्ययं यातं वरानने ततो वैश्यस्य मृत्युर्वै भार्यया सहितस्य वै स्वर्गं यातस्ततो देवी नर्मदामरणादपि 60 वर्षसहस्राणि स्वर्गस्यैव शुभं फलम् भुक्तं बहुविधं देवी भार्यया सहितेन वै। ततः पुण्यक्षये जाते कौमर्त्यौ बभूवतुः धनधान्यसमायुक्तौ पुत्रकन्या विवर्जितौ रुग्णौ दुर्बलगात्रौ च पूर्वकर्मफलेन तौ ऋणसम्बन्धतो देवी विप्रः पुत्रो भवत्तदा। ऋणं यावत् प्रमाणं वै गृहीतं पूर्वजन्मनि तावन्मात्रं गृहीत्वा तु ततो वै मरणं भवेत्। पुनः पुत्रो न तस्यैव 20 वर्षे गते सति तस्य दानं शृणुष्वादौ पूर्वपापक्षयो यतः गृहवित्ताष्टमं भागं ब्राह्मणाय समर्पयेत्। स्वर्णपञ्चफलेनैव पुष्पं च कमलाकृति प्रदद्याद्वेदविदुषे पूर्वपापक्षयो भवेत्। पुनः पुत्रः प्रसूयेत नात्र कार्या विचारणा इति 25ोऽध्यायः।